अस्माभिः परिचयः प्रदत्तः अस्ति। तेषां न केवलं साहित्यशास्त्रे किन्तु अन्येषु बहुषु शास्त्रेषु एतेषां प्रदिशं वर्तते। धर्मशास्त्रविषये एतेषां किं व्याख्यानं भविष्यति इति पूर्वमपि अस्माभिः सूचना प्रदत्ता अस्ति। समयम् अपव्ययीकृत्य साक्षादेव आचार्य श्री मुरली भारद्वाज महोदय प्रार्थये द्वितीय व्याख्यान धर्मशास्त्र परंपरायां कुटुंब व्यवस्था या वर्तते तद्विषये व्याख्यानं कुर्वन्ति। इदानीं साक्षात् प्रार्थयामि। वागर्थाविव संवृत्तं वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरम्। कुटुंब विषये यदुच्यते चेत् आदौ जगद्दम्पत्योः तत्र स्मरणं प्रथमं करणीया वर्तते। समयविलम्बं विना झटिति विषये प्रवेष्टुम् इच्छामि। अत्र धर्मशास्त्रविभागे वर्तमानाः मम सुहृद्वराः सारस्वतबान्धवाः अध्यापकाः छात्राः वयांसः छात्राः छात्रेश्च सर्वेषां मम नमस्कारः। संस्कृतकाव्येषु कुटुम्बव्यवस्था धर्मशास्त्रानुसारिणी चर्चा इत्यमुं विषयम् आधारीकृत्य किञ्चित् वक्तुमीहे। वस्तुतः अयं विषयः न नूतनः नास्ति। प्रायशः सर्वे तेषां किन्तु अन्तर्वैज्ञानिकरूपेण साहित्यस्य एवं धर्मशास्त्रस्य यदि तत्र पृथक् पृथक् विभागाः सन्ति। साहित्याध्ययनविभागः धर्मशास्त्राध्ययनविभागः इति तस्मात् अन्तर्वैज्ञानिकरूपेण एवं तत्र यदि क्रियते चेत् तद् इण्टर्डिसिप्लिनरी इति पठनं यद् वर्तते अधुना तस्य प्रामुख्यमस्ति विशिष्य शोधमण्डले। तस्मात् ये आचार्यछात्राः सन्ति तेषाम् इतोपूर्वं तत्र विद्यावारिधिविषये प्रयत्नः करणीयः। तस्मात् तेषां कृते नूतनानां आशयानां तत्र आविष्कारः भवेत् इति कृत्वा एतादृशः विषयः मया स्वीकृतः मया पठ्यते। वेदेषु पुराणेषु इतिहासेषु एवं धर्मशास्त्रेषु किं बहुना समस्ते संस्कृतसाहित्ये च गार्हस्थ्यस्य माहात्म्यं कोशवर्गं सुदादिकं कुटुम्बं च अधिकृत्य महान् विचारः प्रवृत्तो दृश्यते। यद्यपि वर्णाश्रमधर्माः एतेषां ग्रन्थानां मुख्यतया प्रतिपाद्यविषयाः न भवन्ति काव्येषु ग्रन्थेषु, तथापि मनुष्यकथानुगायिषु तेषु ग्रन्थेषु महात्मभिः महर्षिभिः चतुर्णाम् आश्रमाणां विशिष्य गार्हस्थ्यस्य भूयान् विचारः कृत इत्येतत् स्वभावसिद्धमेव। किन्तु वर्णाश्रमम् अधिकृत्य शास्त्रीयया रीत्या कूलङ्कषो विचारः कृत इत्येतत् स्वभावसिद्धमेव। किन्तु वर्णाश्रमम् अधिकृत्य शास्त्रीयरीत्या कूलङ्कषो विचारः मन्वादिषु मनुस्मृति इत्यादिषु मनुप्रणीतेषु धर्मशास्त्रग्रन्थेषु दृश्यते। क्रिस्तुवर्षस्य आरम्भशतकेषु विरचितेषु आपस्तम्भधर्मसूत्रं, बौधायन धर्मसूत्रं, बृहस्पति स्मृतिः, देवल स्मृतिः,
गौतम धर्मसूत्रं, कौटिल्य अर्थशास्त्रं, मनुस्मृतिः, नारद स्मृतिः, पराशर स्मृतिः, वैखानस सूत्रं, एवं वसिष्ठ सूत्रं, विष्णु स्मृतिः, याज्ञवल्क्य स्मृतिः इत्याद्याः धर्मशास्त्र प्रतिपादकाः प्रमुखाः ग्रन्थाः भवन्ति। तत् सर्वं भवद्भिः पठ्यते। त्रिभिः ऋणैः साकं जायमानः मानवः स्वाध्यायेन, यागानुष्ठानेन, पुत्रोत्पादनेन च तेभ्यो विमुच्येत इति आदिमात् कालात् प्रभृति भारतीयाः जनाः मन्यन्ते। स्वाध्यायेन अथवा ब्रह्मचर्येण आर्षऋणम् एवं यागाद्यनुष्ठानेन दैवऋणम् एवं पुत्रोत्पादनेन पितृऋणम् च मानवः विमुक्तो भवति। प्रागुक्ताद् त्रिविधादपि ऋणात् गृहस्थ एव आत्मानं मोचयितुं शक्नोतीति गार्हस्थ्यम् आश्रमं श्रेष्ठतरं मन्यन्ते महर्षयः। तदुक्तं मनुना यथा वायुं समाश्रित्य वर्तन्ते सर्वजन्तवः तथा गृहस्थमाश्रित्य वर्तन्ते सर्व आश्रमाः। एवं अकृतविवाहस्य पुंसः दैवात् पित्र्याद् वा ऋणात् विमुक्तिरसाध्या। याज्ञिकेषु कर्मसु दम्पत्योः सहैव अधिकारः महर्षिभिः विहितः। धर्मपत्नीं विना यागादिकर्म अनुष्ठातुं न शक्यते। पाणिग्रहणादपि उपरि गृहमेधिनोर्व्रतम् इति आपस्तम्भसूत्रोक्तं। गृहमेधिनोरिति द्विवचनं कस्मात् न केवलं पुरुषस्य क्रियणामपि। गृहमेधिनोरिति द्विवचनम् एकाकिनः पुरुषस्य यज्ञेषु अधिकारः नास्ति इति स्पष्टम् उच्यते। धर्मपत्नी यदि म्रियेत तर्हि तत्सम्बन्धिनीनां क्रियाणां करणादूर्ध्वं पुनर्विवाहः कार्यः इति याज्ञवल्क्यस्मृतिव्याख्याने अपरार्केण आचार्येण अभिहितं दृश्यते। तथा हि भार्यायै पूर्वमालिन्यै दत्त्वाग्निं विधिपूर्वकं पुनर्दारक्रियां कुर्यात् पुनराहानमेव च इति। विधिवत् परिणीतायामेव कन्यायां पुत्रोत्पत्तिम् अनुमन्यन्ते धर्मशास्त्रकाराः। तादृश एव पुत्रः पितरौ पुंनामः नरकात् त्रायत इति धर्मशास्त्रं घोषयति। एतावता देवपितृयज्ञौ कर्तुं कृतपत्नीपरिग्रहः एव शक्नोतीति सिद्धम्। स्मृतिप्रसिद्धेषु षोडशसु संस्कारेषु मुख्यभूतः संस्कारः विवाहः एव इति अस्मिन् विषये धर्मशास्त्रकाराणां मतैक्यम् अस्ति, विमतिर्नास्ति। तत्र षोडशसंस्कारेषु विवाहः मुख्यः। किं तत्र वि इत्युपसर्गः, विवाह इत्यत्र वि इत्युपसर्गः परस्य वः प्रापणे इति धातोः घनि प्रत्यये विवाहशब्दः निष्पद्यते। कुटुम्बव्यवस्थायाः प्रारम्भः विवाहादारभ्यते खलु। उद्वाहः, दारकर्म, दारपरिग्रहणम्, उपयमः, परिणयः, पाणिग्रहणम् इत्यादीनि विवाहवाचकानि पर्यायपदानि भवन्ति।
एतानि पदानि क्वचित् अर्थविशेषमपि सूचयति। विवाहः स्त्रीपक्षे वरपक्षे तस्य प्राधान्यं वरसंस्कारः हिन्दू उद्वाहः एवं न तस्मात् पर्याये इति पूर्णतया वक्तुं न शक्यते अर्थभेदः अस्ति। एवं तथा हि विवाहशब्दः कन्यासंस्कारं सूचयति उद्वाहशब्दस्तु वरसंस्कारं मुख्यतया सूचयति। तदुक्तं काठकगृह्यसूत्रे कन्यासंस्कारो विवाहः इति काठकगृह्यसूत्रे वर्तते तत् वरसंस्कारस्तु उद्वाहः इति। अकृतविवाहः गार्हस्थ्ये विहितानि कर्माणि अनुष्ठातुं नार्हति। विवाहेन संस्कारेण पत्नी पत्युरर्थं सञ्जायते। अर्थवा एषा यत् पत्नी इति श्रुतिवाक्यमपि एतत् सूचयति। अर्थमर्थेन सङ्गतं किल पूर्णतां पूर्णमिति कथ्यते। अर्थमर्थेन सङ्गतं पूर्णं भवति। तथा च विवाहसंस्कारेणैव पूर्णता प्राप्यते इति बोध्यते। पादनात् पतिः पत्नी च अभवताम् इति कृष्णयजुर्वेदीये मन्त्रः आदिमां सृष्टिकथां प्रतिपादयति। तथा हि कथा कीदृशी वर्तते तथा हि सृष्टेः प्राक् स्रष्टा एकाकी विरसश्च आसीत् विरसः आसीत्। तादृशात् वैरस्यात् आत्मानं मोक्तुम् इच्छन् सः परस्परं कृतपरिरम्भमाणौ स्त्रीपुरुषौ यावत् स्यातां तावत् स्वकीयं शरीरम् उपबृंहायामास। यावत् तद्भवति तावत् शरीरस्य उपबृंहणं कृतं ब्रह्मणा उपबृंहयामास। ततः बृहत् स्वं शरीरं तव स्त्रीपुरुषयोः मिलित्वा यत् पूर्णरूपं भवति उपबृंहणेन तादृशशरीरस्य बृहत्कायस्य किं कृतं बृहत् स्वं शरीरम् अर्धशः भूमौ पातयामास। अर्धरूपेण तत्र भूमौ पातयामास। ततश्च पतनात् पत्नी च सञ्जाता। ततश्च पतनात् पतिः पत्नी च समभूताम् इति कृष्णयजुर्वेदः ख्यापयति। तथा च एकस्यैव द्वे तुल्ये अर्थे पतिश्च पत्नी च स्त इति आयाति फलितमेव। अत एव विवाहसंस्कारेण पत्नी पत्युरर्थभूता जायते इति धर्मशास्त्राणि उद्घोषयन्ति। दम्पती इति पदं पदद्वयघटितं वर्तते। ऋग्वेदे दम् इति पदं गृहवाचकत्वेन प्रयुज्यते। ततश्च दम्पती इति पदस्य गृहपतिरित्यर्थः सिद्ध्यति। विश्वासां त्वां विशाम्पतिं हवामहे सर्वासां समानं दम्पतिम् इत्यादिषु ऋग्मन्त्रेषु प्रागुक्तः अर्थः अस्माभिः दृश्यते। भर्ता हि भार्यायाः प्रभुरित्येष प्राचां सङ्कल्पः पश्चात् कालिदासादीनां महाकवीनां कृतिषु अपि विलोकयितुं दृश्यते। तथा हि कुमारसम्भवे उपपन्ना हि दारेषु प्रभुता सर्वतोमुखी इति वाक्यं तदेव सूचयति। गृहस्य अधिपतित्वेन पतिं पत्नीं च सङ्कल्प्य केचन मन्त्राः पश्चात्काले प्रसिद्धिं प्राप्ताः। जायावती इति द्वन्द्वसमासः प्रकृते स्मर्तव्यताम् अर्हति। यतोहि उभयपदार्थप्रधानः द्वन्द्वः इति वचनात्
प्रागुक्ते पदे द्वयोः जायापदी पदार्थयोः तुल्यं प्राधान्यं विद्यते। एवं मे मेनैव तन्वः शुभमाने दम्पतीव क्रतुविदाजनेषु इत्याद्याः मन्त्राः स्त्रीणाम् अधिकारस्य वृद्धिं सूचयन्ति। गृहस्य जायायाः गृहस्य नाम जायायाः पतिरित्यर्थे गृहस्य जाया इत्यर्थः गृहस्य नाम जायायाः पतिरित्यर्थे प्रयुज्यमानं दम्पती पदं गृहस्य स्वामिनौ इत्यर्थे परिणय्य वैदिककाले एव प्रयोक्तुम् आरब्धा। दम्पत्योः तुल्यप्राधान्यं सञ्जातं। प्रागेव नासीत्। तदनन्तरं वेदकाले एव दम्पत्योः तुल्यप्राधान्यम् आरब्धम् इति मन्ये। दम्पत्योः परस्पररीत्या जायमाना प्रीतिः रतिः प्रजार्थैव भवितव्या। प्रजार्थमेव तद् सा रतिः भवितव्या इति स्मृतिकाराः कथयन्ति। दम्पत्योः सहवासेन धर्म अर्थकामाः त्रयः पुरुषार्था अपि फलन्तीति प्रत्यक्षसिद्धमेव। धर्मशास्त्रेषु अष्टविध मया पूर्णतया न पठ्यते। यथा यथा यत्र प्राधान्यमस्ति अस्मिन् विषये सङ्गच्छति तदेव स्वीक्रियते, मुख्यमेव क्रियते समयाभावः। धर्मशास्त्रेषु अष्टविधाः विवाहाः प्रतिपादिताः सन्ति। तेषु प्रथमे चत्वारः प्रायप्रशस्ताः अत एव ग्राह्याः इति। शिष्टचत्वारः पश्चात् इन् द लिस्ट् मध्ये अप्रशस्ताः अत एव त्याज्या इति च धर्मशास्त्रग्रन्थेषु उपलभ्यते। अस्मिन् विषये ब्राह्मणादि वर्णभेदेन महान् भेदः आचार्ये उच्यते। विवाह संस्कारमनुबन्धेषु कर्मसु सर्वेषाम् आचार्याणां मतभेदो विद्यते इत्येतत् अत्र प्रस्तावना अर्हतां याति। यतोहि तथापि अनिन्दितैः स्त्रीविवाहैः अनिन्द्या भवति प्रजा इति इत्यस्मिन् विषये सर्वेषाम् एकाभिप्रायः वर्तते। अनिन्दितैः स्त्रीविवाहैः अनिन्द्या भवति प्रजा इत्यस्मिन् विषये सर्वेषां मतैक्यमस्ति। अप्रशस्तेन प्रतिलोमेन च विवाहेन जायमानाः पुत्राः धर्मानुष्ठाने अनर्हाः भवन्तीति गौतमो मन्यते। गौतमधर्मशास्त्रे दृश्यते। विवाहे वधूवरयोः वयोविषयेपि धर्मशास्त्रकाराणां मतभेदाः सन्ति दृश्यते। भार्याधीनं भवतीति मनु अभिप्रैति। सर्वं भार्याधीनं भवतीति मनु अभिप्रैति। तदुक्तं तेषां श्लोकः अपत्यं धर्मकर्माणि शुश्रूषा रीतिरुत्तमा दाराधीन कथा स्वर्गः पितॄणाम् आत्मनश्च। अन्यदपि मनुना प्रोक्तं तथा हि त्रीणि वर्षान्युदीक्षेत कुमारी। त्रीणि वर्षान्युदीक्षेत कुमारी ऋतुमती सती। ऊर्ध्वन्तु कालादेतस्मात् बिन्देन सदृशं पति। विवाहविषये स्त्रीभ्यः प्रदीयमानं बृहत् स्वातन्त्र्यं बिन्देन सदृशं पति इति तत्र स्वातन्त्र्यं प्रदत्तं दृश्यते। स्वयंवररूपेण स्वातन्त्र्यं दत्तं वर्तते। विवाहविषये स्त्रीभ्यः प्रदीयमानं बृहत् स्वातन्त्र्यम् एतदिति बहु न वक्तव्यं। तद् स्पष्टं वर्तते। पश्चात्तने काले स्त्री बलवत्तरा जायते, बहुतरं स्वातन्त्र्यं प्राप्नोति च अस्माभिः द्रष्टुं शक्यते। तदेतत् आरण्यकेषु उपनिषत्सु च स्पष्टमवलोक्यते। अनन्तरस्मिन् काले श्रीशङ्करभगवत्पादाः स्वकीये
सौंदर्य लहर्याख्ये स्तोत्रे शक्तिस्वरूपिणीं देवीं विना भगवान् परमेश्वरः चलितुमपि न शक्नुयादिति वर्णयामास। शिवशक्त्यायुक्तो यदि भवति शक्रप्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिञ्जादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यप्रभवति। See how beautifully, very nicely, very beautifully he has presented the significance of woman. Shiva Shakti Ityadinam Ardhamiyam Pumso Jayeti. Ardhamiyam Pumso Jayeti Vaidikaha Sankalpaha Eva Paschat Ardhanarishwara Sankalpena Evam Shiva Shakti Ayukro Ityadi Shlogeshu Varnyamanam Vastu Tadeva Anyantimapi Nasti. Ardhanarishwara Sankalpasya Bijavavam Akaro. अयं मन्त्ररूपः आशयः। द्विकलत्रस्य पुंसः जायमाना अनर्थपरम्परा। द्विकलत्रस्य जायमाना अनर्थपरम्परा कविभिः हास्यमय्या शैल्या वर्ण्यते। तथा हि श्लोकः वीक्षताम्। एका भार्या प्रकृतिचपला चंचला च द्वितीया पुत्रोऽनङ्गस्त्रिगुणविजयी मन्मथो दुर्निवार शेषशय्या वसनमुदति वाहनं पन्नगारि स्मारं सुगृहचरितं दारुभूतो मुराय मृता तत्पद्यम् आनुषङ्गेन मया उक्तं तदेव अन्यत् मृतायां पत्न्यां पतिः चित्रप्रतिमादिरूपया तन् प्रतिकृत्य भार्यायाः प्रतिकृत्य तत् संकल्पे कृत्वा वैदिकानि कर्माणि अनुष्ठातुमर्हति इति अधो निर्दिष्टे वाक्ये प्रतिपादितमस्ति। तथा हि मृतायामपि भार्यायां वैदिकानि न हि त्यजेत् उपाधिनापि तत् कर्म यावज्जीवं समाचरेत् इति। भगवान् श्रीरामचन्द्रः तथाविधया रीत्या क्रतुमश्वमेधं समापयति रामायणे दृश्यते स्म। प्रायः बहुभार्यात्वं न स्वीकार्यं मन्यते धर्मशास्त्रकः। बहुभार्यत्वं नाङ्गीक्रियते, तथापि बहुभार्यत्वमस्ति। नियमोल्लङ्घनं सर्वत्र दृश्यते अस्माभिः। बहुवल्लभा तथा हि बहुवल्लभा राजानः श्रूयन्ते इति इत्याद्युक्तयः राज्ञां बहुभार्यात्वं अनुमन्यन्ते। नैका भंगेन स्वयं नौकाभंगेन शाकुन्तले एका कथा वर्तते। नौकाभंगेन कस्यचित् धनिकस्य श्रेष्ठिनः मरणं श्रुत्वा तत्र महाराजः दुष्यन्तः एवं कथयति, बहुभार्यस्य तस्य यस्यां कस्याञ्चिदपि भार्यायां गर्भाङ्कुरो वर्तते वा न वा इति अन्विष्य ज्ञेयमिति। यतोहि यद्यस्ति तदीयं स्वं धनं, तस्य धनं नौकाभङ्गेन विनष्टस्य तस्य धनं यदस्ति तद् स्वं सकलं तस्यै देयमिति। गर्भिण्याः भार्यायाः कृते तद् दातव्यमिति देयम्। च तद् मन्त्रिणः आज्ञापितवानिति, दुष्यन्तेन आज्ञापितवानिति अभिज्ञानशाकुन्तले महाकविना कालिदासेन प्रतिपादितं दृश्यते। सल्सुपि बहुषु धर्मशास्त्रनियमेषु सामान्याः जनाः तान् सर्वान् अक्षरशः न अनुसरन्ति इत्यत्र च बहवो दृष्टान्ताः तत्र उपलभ्यन्ते। बहवः नियमाः बहवः सन्ति, किन्तु तत्सर्वं पूर्णतया नाङ्गीक्रियते सर्वैः। कालिदासकाव्येषु नायकाः प्रायेण एकपत्नीव्रतिनः भवन्ति। ऋते अग्निमित्र अग्निवर्णः, अग्निमित्रः अग्निवर्णः, अग्निवर्णः रघुवंशे, अग्निमित्रः तत्र मालवीय अग्निमित्रे। एतानि हित्वा अन्ये सर्वे नायकाः प्रायशः एकपत्नीगृहशालिनः वर्तन्ते। अभिज्ञाशाकुन्तलस्य नायकः दुष्यन्तः बहुपत्नीकः भवति। तत्र तु
बहुपत्नीकः अस्ति, किन्तु कस्मात् बहुपत्नीत्वम् इति तत्र न्यायमस्ति। तत्र तु अपत्यतारूपं हेत्वन्तरं विद्यते। अपत्यं नास्ति इति कृत्वा पुनः विवाहः कृतः इति तत्र सूचना वर्तते। सोऽयं न लोके वेदे वा जातुधर्म प्रशस्यते, लोकधर्माविरुद्धं त्वं नाधर्मं धर्मविच्छिति इति अस्ति। इति प्रसिद्धं वर्तते अयं श्लोकः। तदा इदं पूर्वैरपि कृतमतो अस्माभिरपि क्रियते इति युधिष्ठिरेण प्रागेव उक्तं। तत्र महाभारते दृश्यते, न गृहं गृहमित्याहुः गृहिणी गृहमुच्यते इति श्लोकांशः स्त्रियाः प्राधान्यं तासु समादरं च सूचयति। गृहं यदि गृहिणी तर्हि गृहपतिः गृहिणीपतिः भवेत्, अर्थात् भार्यायाः स्वामी भवेत् इति सिद्ध्यति। तथाविधः कश्चित् दुरर्थः तत्र व्याख्याने निगूढो वर्तते। तद् व्याख्याय येन केनापि प्रकारेण तत् कर्तुं शक्यते, किन्तु कथं करणीयम् इति अधुनापि संशयः वर्तते। तथाविधः कश्चित् दुरर्थः अस्ति, तत्र व्याख्याने निगूढो वर्तते। अपत्नीको यज्ञानुष्ठाने अनर्हो भवति इति वैदिकः अभिप्रायः। अपत्नीकः यज्ञादिकर्मसु तस्य अधिकारः नास्ति। सपत्नीकस्यैव पुंसः वैदिकक्रियार्हत्वं स्फुटीकरोति। कुटुम्बे पितृत्व मातृत्व सुतत्वादिषु सम्बन्धेषु मातृत्वरूपः सम्बन्धः नितराम् उत्कृष्टः। मातृपुत्रसम्बन्धः अतीव विशिष्टः। अन्यत् सर्वं तादृशं नास्ति, तादृशवैशिष्ट्यं नास्ति। तत्रापि मातुः प्राधान्यं, स्त्रीणां प्राधान्यं तत्र सूचयति। महाभारते प्रतिपादितं यथा भस्त्रा माता पितुः पुत्रो येन जातः स एव वा भरस्व पुत्रं दुषन्त मा अवमंस्था शकुन्तला। प्रसिद्धं पद्यम्। एतत् पद्यम् आधारीकृत्य एव अभिज्ञानशाकुन्तलकथा प्रचलति किल। तस्मात् भरस्व पुत्रं दुषन्त मा अवमंस्था शकुन्तला इति एतादृशेषु श्लोकेषु सल्सुपि एतादृशश्लोकाः सन्ति, किन्तु भगवत्पादः शङ्करभगवत्पादः मातुविषये एवं वर्तते। आस्तां तावदीयं प्रसूतिसमये दुर्वारशूलव्यथा नैरुच्यं तनुशोषणं मलमयी शय्या च सहवल्सरी एकस्यापि न गर्भभारभरणक्लेशस्य यस्य अक्षमो दातुं निष्कृति उन्नतोऽपि तनयस्तस्यै जनन्यै नमः। अतीव प्रौढतया तादृश मातृवन्दनं कुत्रापि वर्तते। मातृपञ्चकमिति भगवत्पादे विरचितं पद्यमस्ति, स्तोत्र कदम्बमस्ति। तत्र आदौ विद्यमानं पद्यं मया अत्र आविष्कृतम्। एवं किञ्चित् मया क्रियते, बहु अस्ति, किन्तु एकोपरात्मकतया अवश्यम् अपेक्षितः। पत्नी धर्मार्थकामानां कारणं प्रबलं स्मृतम् अपत्नीको न मे भूव कर्मयोग्यो न जायते इति विवाहनिश्चयकालेऽपि मातुलिङ्गितं पित्रा अनुवर्तितव्यम्। स्वपुत्र्याः विवाहः, പക്ഷേ तत्र पितुः तत्र स्वातन्त्र्यं नास्ति। तस्मिन् विषये मातुः सकाशं प्रष्टव्यम्, अनुवादः स्वीकर्तव्यः, तदनन्तरमेव करणीयं। तत्र अनुमतिः तत्र स्वीकर्तव्या, मातुः अनुमतिः तत्र श्रेष्ठा वर्तते। तत्रैव तस्याः एव अधिकारः इति एतादृशं वर्तते। तद् न केवलम् उच्यते, तत् काव्येषु अस्ति। एवमेवं तद् यथा यतोहि भगवतः परमेश्वरस्य निर्देशानुसारं कन्या प्रार्थनार्थं हिमवतो गृहं गताः सप्तर्षयः, ब्रोकर्स् सामान्यरूपेण न भवति, सप्तर्षयः ते ब्रोकर्स् भवति विवाहस्य। तादृशाः महान्तः जनाः तत्र ब्रोकर्स् रूपेण तत्र गतवन्तः। तत्र गत्वा
हिमवतो गृहं गताः सप्तर्षयः षष्ठसर्गे वर्ण्यते। तदा पत्न्याः मेनायाः मनः अवगमनार्थं कृता वर्णना कृत्या भवति। वासवे तद् अतीव विशदतया प्रतिपादयति। गान्धर्वविवाहस्य तत्र प्रामाण्यम् अङ्गीकुर्वता कालिदासेन तस्य दोषश्च प्रदर्श्यते। गान्धर्वविवाहः अस्ति, तत्र कस्यापि अङ्गीकारः न आवश्यकः गान्धर्वविवाहस्य, किन्तु तस्य प्रशंसा अस्ति, यतोहि धर्मशास्त्रानुसारेण तदपि विवाहः वर्तते। किन्तु तदपि विवाहत्वेन अङ्गीकृतस्य इत्यपि तत्र विमतिर्वर्तते कालिदासस्य। तादृशविवाहस्य इच्छा नास्ति कालिदासस्य। गान्धर्वेण विवाहेन बह्वो राजर्षिकन्यकाः श्रूयन्ते परिणीताश्च पितृभिश्च अभिनन्दिताः। पश्चात्कालं ते अभिनन्दिताः विवाहानन्तरं, विवाहसमये न ज्ञातं, किन्तु तदनन्तरं तेषाम् अनुमोदनमपि सञ्जातम्। अस्तु, किन्तु वस्तुतः तस्य विषये कालिदासस्य अभिप्रायः अन्तिमे घट्टे वर्तते, पञ्चमाङ्गे। तैरुक्तम् अतः परीक्ष्य कर्तव्यं विशेषात् सङ्गतं रः अज्ञानहृदयेषु एवं वैरी भवति सौहृदं। सौहृदं वैरी कृतं किल, तत्र शाकुन्तले तदेव सञ्जातम्। अतीव समीचीनतया कालिदासः स्वकीय अभिप्रायः तत्र आविष्कृतः इति तस्य गान्धर्वस्य रहस्यविवाहस्य दोषान् अपि प्रतिपादयति कालिदासः। विधिवत् परिणीता सत्पत्नी समस्तानां धर्माणां मूलकारणं तथा त्रिवर्गाणां संवादयित्री, धर्म अर्थ काम संवादयित्री च भवतीति धर्मशास्त्रे निस्सन्देहं प्रख्यापितम्। वस्तुतः त्रयाणामपि इति न, यतोहि धर्म अर्थ काम रूप पुरुषार्थः उपायरूपः भवति तस्य मोक्षस्य। यदि उपायलब्धिः वर्तते चेत् उभयलब्धिः वर्तते। पूर्णतया यदि उपायः लभ्यते चेत् धर्मपत्न्या यदि उपायाः सर्वे यदि पूरयितुं शक्यते चेत् अवश्यम् उभयस्यापि ग्रहणम्, उभयसिद्धिः उभयाधिः तस्मात् कर्तुं शक्यते। तस्मात् तादृशवर्णना तत्र अस्ति। एवं स्त्री परतन्त्रा भवति इति धर्मशास्त्रकारैः उच्यते इति केषाञ्चित् वादानाम् एवं तत्र दोषयुक्तः असम्यक्तया दुष्टतया तत्र किञ्चित् आरोपः वर्तते। तस्य अयम् अभिप्रायः। स्त्री परतन्त्रा भवति इति धर्मशास्त्रकारैः उच्यते।